सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। उत्तङ्कमेघाः। महाभारतस्य युद्धस्य अनन्तरं श्रीकृष्णः द्वारकां प्रति प्रस्थितः। मार्गे सः महर्षिम् उत्तङ्कम् अपश्यत्। उत्तङ्कः युद्धविषयं न जानाति स्म। अतः सः कुरुपाण्डवयोः भ्रातृभावः प्रवृद्धः किम्, सर्वे सुखिनः सन्ति किम् इत्यादीन् प्रश्नान् अपृच्छत्। तदा कृष्णः युद्धवार्तादिकं निवेद्य न दिष्टमप्यतिक्रान्तुं शक्यं बुद्ध्या बलेन वा इति अवदत्। तच्छ्रुत्वा कुपितः उत्तङ्कः, यस्मात् शक्तेन ते कृष्ण न त्राताः कुरुपुङ्गवाः सम्बन्धिनः प्रियाः तस्मात् शप्स्येऽहं त्वाम् असंशयम् इति वदन् कृष्णं शप्तुम् उद्युक्तः अभवत्। कृष्णस्तु तं सान्त्वयित्वा तत्त्वम् उपदिश्य, अधर्मे वर्तमानानां सर्वेषाम् अहमच्युतः धर्मस्य सेतुं बध्नामि चलिते चलिते युगे इति वदन् स्वमहिमानं विवृतवान्। तदा मुनिः भगवतः यथार्थं स्वरूपं ज्ञातवान्। यत् विश्वरूपम् अर्जुनः दृष्टवान् तदेव रूपं मह्यमपि दर्शय इति सः श्रीकृष्णं प्रार्थयामास। ततः वासुदेवं विश्वरूपं दर्शितवान्। हृष्टः मुनिः कृष्णं स्तोत्रैः तोषयामास। गोविन्दः अवदत्, अपेक्षितं वरं याच इति। मुनिः तु विश्वरूपदर्शनमेव अद्भुतः वरः, अतः अन्यत् किमपि न इच्छामि अहम् इति अवदत्। मम दर्शनं मोघं मा भूत्, अतः किमपि याच इति अवदत् कृष्णः। तदा मुनिः, अस्यां मरुभूमौ जलं तु अतिदुर्लभम्, अतः यदा अहम् अपेक्षां कुर्यां तदा जलं प्रत्यक्षीभवतु इति अवदत्। तथास्तु इति उक्त्वा कृष्णः ततः अन्तर्हितः अभवत्। कतिचित् दिनानि अतीतानि। कदाचित् तृषितः उत्तङ्कः जलप्राप्त्यर्थं कृष्णं स्मृतवान्। तदा कश्चन मातङ्गः शुनकैः सह तत्र आगतः। तस्य पादसमीपे जलधारा प्रादुर्भूता। एहि उत्तङ्क, स्वीकुरु मत्तः जलम् इति मुनिम् अवदत् सः। मुनिः मातङ्गात् जलस्वीकरणं तिरस्कृतवान्। अतः मातङ्गः ततः प्रतिगतवान्। तस्य स्थाने कृष्णः एव स्थितः आसीत्। मुनिः मातङ्गस्रोतसा जलं दत्तवन्तं कृष्णं निन्दितवान्। तदा कृष्णः, मम आज्ञया इन्द्रः एव अमृतं ते दातुम् आगतः आसीत्। सः आदौ एव मनुष्याणां कृते अमृतप्रदानं न युक्तम् इति निवारितवान्, किन्तु मम निर्बन्धेन एवम् आगतः आसीत् इति अवदत्। अहो, स्वापराधेन एव अहम् अमृतपानात् वञ्चितः अभवम् इति खेदम् अन्वभवत् मुनिः। तदा कृपाविष्टः कृष्णः मुनेः सलिलेप्सां पूरयितुम् उपायान्तरं सूचितवान्। यदा त्वं तृषार्तः प्रार्थयेथाः तदा आकाशे मरुभूमौ अपि मेघाः जलपूर्णाः भूत्वा जलं दास्यन्ति इति। ते एव मेघाः उत्तङ्कमेघाः इति ख्यातिं गताः। कृष्णस्य वाक्यानुसारम् इदानीमपि उत्तङ्कमुनिः तृषार्तान् जनान् मरुभूमौ तर्पयितुं मेघान् प्रार्थयति। ते मेघाः जलप्रदानेन जनान् हर्षयन्ति।